ॐ पृथिवीभ्यः पशोपुष्टपश्चमावहतीवरञ्चलिशो दशा भाग्यं त्रिवर्तसंयुक्तं मन्दिराज्योतिषं मया गृहाणमङ्गलं देवात्रैलोक्यं दिविरावः भक्त्यादीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकात् घोरात् दिव्यज्योतिर्नमोऽस्तु ते। दीपराजाय नमः। आवाहयामि स्थापयामि पूजयामि अनध्यानं वन्दे शम्भुमापदं सुरगुरुं वन्दे वन्दे सूर्यशराङ्गवन्दे वन्दे भक्तजनाश्रयदुर्गं वन्दे शिवं ध्यायामि आवाहयामि आसनं समर्पयामि। ఓం నమః శివాయ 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 ఓం నమః శివాయ। समर्पयामि मुखे शुद्धाय परमात्मनं समर्पयामि मुखे शुद्धाय परमात्मनं समर्पयामि स्नानं समर्पयामि स्नानं समर्पयामि शुद्धोदकस्नानं समर्पयामि स्नानान्ते आचमनं समर्पयामि वस्त्राणाम् उपवीतार्थम् अक्षरान् समर्पयामि दिव्यश्रीगन्धां धारयामि हरिद्रान् कुङ्कुमलेपनं समर्पयामि अक्षरान् समर्पयामि पुष्पैश्च पूजयामि। ओम सुमुखाय नमः, ओम एकदन्ताय नमः, ओम कपिलाय नमः, ओम गजकर्णिकाय नमः, ओम लंबोदराय नमः, ओम विकटाय नमः, ओम विघ्नराजाय नमः।